योगप्रद गणेशस्तोत्रम्। कपिल उवाच। नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रे नमो नमः। आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः। देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय ते नमो नमः। सांख्याय वैविदेहानां संयोगानां निजात्मने चतुर्णां पञ्चमायैव सर्वत्र ते नमो नमः। नामरूपात्मकानां वै शक्तिरूपाय ते नमः। आत्मनां रवये तुभ्यं हेरम्बाय नमो नमः। आनन्दानां महाविष्णुरूपाय नेतिधारिणां शङ्कराय च सर्वेषां संयोगे गणपाय ते। कर्मणां कर्मयोगाय ज्ञानयोगाय जानतां समेषु समरूपाय लम्बोदरा नमोऽस्तु ते। स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः। तेषामभेदभावेषु स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणां योगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगाद भक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तम। श्रीगणेश उवाच। त्वया कृतं मदीयं यत् स्तोत्रं योगप्रदं भवेत् धर्मार्थकाममोक्षाणां दायकं प्रभविष्यति इति श्रीमुद्गलपुराणे योगप्रद गणेशस्तोत्रं समाप्तम्। श्री गणेश ध्यानम्। ध्यायेत् हृदाब्जे शोणाङ्गं वामोत्सङ्गविभूषय सिद्धलक्ष्म्या समाश्लिष्टा पार्श्वमर्धेन्दुशेखरं। वामादः करतो दक्षादः करान्तेषु पुष्करे परिष्कृतं मातुलुङ्गं गदा पुण्ड्रेक्षुकार्मुकै शूलेन शङ्खचक्राभ्यां पाशोत्पलयुगेन च शालिमञ्जरिकास्वीयदन्ताञ्जलमणिघटै स्रवन्मदं च सानन्दं श्रीपत्यादिसंवृतम् अशेषविघ्नविध्वंसनिघ्नं विघ्नेश्वरं भजे। श्रीगणेश मूलमन्त्रम्। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरद वरद सर्वजनं मे वशमानय स्वाहा।